वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। जे रामकृष्णः इत्यभिधानकः अहं तिरुपतिराष्ट्रीयसंस्कृतविद्यापीठस्य व्याकरणविभागे आचार्योऽस्मि। अद्य महाभाष्यस्य सप्तमे आह्निके एचैघ्रस्वादेशे इति सूत्रमाश्रित्य व्याख्यानं प्रस्तोतुम् अभिलषामि। अस्य पाठस्य मुख्यांशाः भवन्ति प्रस्तावना, उपोद्घातः, सूत्रस्य लघुव्याख्यानं, सूत्रारम्भविषयिणी शङ्का तत्समाधानं, सवर्ण अकार निवृत्त्यर्थं सूत्रस्य आवश्यकता, दीर्घाणामिकां प्राप्तिः इति शङ्का, तस्याः शङ्कायाः निवारणं, एचैघ्रस्वादेशे इति सूत्रस्य प्रत्याख्यानप्रकारः, एवं पाठस्य सारः इत्येते अंशाः अस्मिन् पाठे प्रस्तूयन्ते। अष्टाध्याय्यां प्रथमाध्यायस्य प्रथमे पादे इदं सूत्रं पठितम् एचैघ्रस्वादेशे इति। 48तममिदं सूत्रम्। एचः इक् ह्रस्वादेशे इति पदविभागः त्रिपदं सूत्रमिदम्। ह्रस्वो नपुंसके प्रातिपदिकस्य इत्येकं सूत्रं वर्तते। क्लीबे अजन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति सूत्रार्थः। उदाहरणं श्रियं पाति इति यत् कुलं तत् श्रीपम्। अत्र वस्तुतः श्रियं पाति इत्यस्मिन् अर्थे श्री अं नाम कर्मोपपदपूर्वकात् पा रक्षणे इत्यस्मात् धातोः आतोनुपसर्गे कः इति सूत्रेण कप्रत्ययः तत्र कृतः। श्री आका वस्तुतः आकारान्तः पुंलिङ्गः यदा भवति श्रीपाः श्रीपौ श्रीपाः इति। नपुंसके तु ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेण आकारस्य ह्रस्वे अकारे ज्ञानशब्दोद्रूपाणि भवन्ति श्रीपं श्रीपे श्रीपानि इति। एवं प्ररै प्रकृष्टः राः धनं यस्य इत्यस्मिन् अर्थे प्ररै इत्यत्र ऐकारस्य स्थाने ह्रस्वेकारे कृते प्ररि प्ररणि प्ररिणि इत्यत्र ह्रस्वः इष्टः। एवं प्रद्यो इति शब्दः अस्ति न प्रकृष्टा द्यौः यस्मिन् अहनि इत्यत्र ओकारस्यापि स्थाने ह्रस्वः इष्टः। अत्र अकार इकारयोः अकार उकारयोश्च प्राप्तिः अस्ति क्रमेण। नाम प्ररै इत्यत्र ऐकारस्य स्थाने ह्रस्व इत्युक्ते अकारः प्राप्नोति इकारस्य प्राप्नोति। एवं प्रद्यो इत्युक्ते ह्रस्वः ह्रस्वोनपुंसके प्रातिपदिकसूत्रानुसारेण ह्रस्वः इत्युक्ते अकारः प्राप्नोति उकारस्य प्राप्नोति। एवं स्थिते प्रकृतसूत्रम् अर्थात् एचैघ्रस्वादेशसूत्रं किं करोति इत्युक्ते अकारः न कदापि प्रवर्तते किन्तु इकारः एव प्रवर्तते ऐकारस्य। एवं ओकारस्य औकारस्य च उकारः एव प्रवर्तते इत्येवं रीत्या नियमं करोति। तदर्थमिदं सूत्रम् इति। महाभाष्ये प्रकृतसूत्रस्य विषये नाम प्रकृतसूत्रप्रयोजनस्य विषये शङ्का कृता, तस्याः शङ्कायाः निवृत्तिः। एवं दीर्घाः इकः प्राप्नुवन्ति इत्याक्षेपः विहितः, तस्याक्षेपस्य वारणम्। एवं सूत्रप्रत्याख्यानम् इत्येवमाद्याः अंशाः अस्मिन् पाठे निरूप्यन्ते। सूत्रस्य लघुव्याख्यानम् अत्र एवं कर्तुं शक्यते। आदौ पदविभागः एचः इक् ह्रस्वादेशे इति पदविभागः त्रिपदं सूत्रमिदम्। आदिश्यते असौ इति आदेशः, ह्रस्वश्च असौ आदेशश्च ह्रस्वादेशः, तस्मिन् ह्रस्वादेशे इति। एचः इत्यत्र यतश्च निर्धारणम् इति सूत्रानुसारेण निर्धारणे षष्ठी विभक्तिर्भवति। एवं स्थिते निर्धारणे षष्ठी विभक्तेः
कारकप्रकरणे उदाहरणानि प्रोक्तानि यथा छात्राणां छात्रेषु वा मैत्रः पटुः, गवां गोषु वा कृष्णा बहुक्षीर, नराणां नृषु वा नरेषु वा ब्राह्मणश्रेष्ठः इत्येवमादि। किञ्चित् सूक्ष्मतया पश्यामश्चेत् यस्मात् समुदायात् विभागः क्रियते तत्समुदायवाचकं यत् प्रातिपदिकं तस्मात् बहुवचनान्तमेव दृश्यते। यथा नराणां नरेषु, छात्राणां छात्रेषु इत्येवं। तद्रीत्या अत्रापि सूत्रे एचः इत्यत्र यथा यतस्य निर्धारणमिति सूत्रेण षष्ठीविभक्तिः स्वीक्रियते चेत् अवश्यम् एचां नाम पूर्वमुक्तं किल, यथा नराणां छात्राणां गवाम् इति यथा बहुवचनं कृतं तद्रीत्या अत्रापि बहुवचनमेव कर्तव्यं वर्तते। किन्तु सौत्रम् एकवचनमत्र नाम सूत्रकारेण कृतत्वात् एकवचनान्तप्रयोगः एचः इति। एचः नाम एवो ऐ औ इति चतुर्णां सन्ध्यक्षराणां प्रत्याहारः एच् इति। एवं अयोच्। एवं स्थिते ह्रस्वादेशः प्रवर्तते इत्युक्तं। ह्रस्वः नाम एचः स्थाने नाम एवो ऐ औ इति चतुर्णां वर्णानां स्थाने ह्रस्वः इत्युक्ते अकारः इकारः उकारः इति त्रयाणां सम्भवो अस्ति। अत्र कथञ्चित् अकारः वारणीयः, इकार उकारयोरेव प्रवृत्तिः अङ्गीकर्तव्या च। सम्प्रति उदाहरणं पश्यामः। स्मृतेः स्मृतः इहि मन्मथार्थवाचकः इति शब्दः। स्मृतः इहि मन्मथः येन सः स्मृतेः पुरुषः नाम येन पुरुषेण मन्मथः स्मृतः तस्य पुरुषस्य नाम स्मृतेः इति। शोभनः स्मृतेः येन तत् इति नपुंसकलिङ्गे वस्तुतः सुस्मृते इति एकारान्तं प्रातिपदिकम्। प्रकृतसूत्रेण एकारस्य स्थाने ह्रस्वादेशः इत्युक्ते इकारादेशः भवति। तेन सुस्मृति सुस्मृतिनि सुस्मृतिनि इत्येवं वारिशब्दोद्रूपाणि भवन्ति। एवमेव प्रकृष्टः राः धनं यस्मिन् कुले तत् इत्यर्थे प्ररै इति वर्तते। अत्र ऐकारस्य स्थाने इक् नाम इकारः भवति। तेन प्ररिप्रेरणी प्ररीणि पूर्वं यथा वारिशब्दवत् अत्रापि एवमेव। एवं शोभना नौः यस्मिन् तत् इत्यस्मिन् अर्थे सुनौ इति औकारस्य स्थाने इक् नाम उकार भवति। सुनु सुनुनि सुनूनि इति मधुशब्दोद्रूपाणि भवन्ति इति। एतावता स्थूलतः सूत्रस्य व्याख्यानं कृतं। सम्प्रति महाभाष्यरीत्या किञ्चित् द्रक्ष्यामः। अत्र किमर्थमिदमुच्यते इति शङ्का कृता। नाम अस्य सूत्रस्य प्रयोजनं किम् इति प्रष्टुराश्रयः। समाधानमुक्तं एच इग्वचनं सवर्णाकारनिवृत्त्यर्थं एच इग् भवति इत्युच्यते। सवर्णनिवृत्त्यर्थम् अकारनिवृत्त्यर्थञ्च सवर्णनिवृत्त्यर्थं तावत् एङो ह्रस्वादेशशासनेषु अर्ध एकारः अर्ध ओकारो वा मा भूत् इति। अकारनिवृत्त्यर्थञ्च इमौ ऐचौ समाहारवर्णौ मात्रा अवर्णस्य मात्रा इवर्णो वर्णयोः तयोः ह्रस्वशासनेषु कदाचित् अवर्णः स्यात् कदाचित् इवर्णो वर्णौ मा भूत् कदाचित् अवर्णम् इत्येवमर्थमिदमुच्यते इति भाष्यकाराणां पङ्क्तयः। एतासां पङ्क्तीनां विवरणं दीयते। किमर्थमिदमुच्यते इति शङ्किता शङ्कते। नाम वक्ष्यमाणरीत्या सूत्रं विना अपि प्रयोजनं सिद्ध्यति।
नाम अस्य सूत्रस्य यानि यानि प्रयोजनानि सन्ति तानि सर्वाण्यपि प्रयोजनानि प्रकारान्तरेण सिद्ध्यन्ते। किं तत् प्रकारान्तरम् इत्युक्ते अग्रे वक्ष्यमाणं वर्तते। अतः वक्ष्यमाणया रीत्या सूत्रं विनापि अस्य सूत्रस्य प्रयोजनानि सिद्ध्यन्ते एव किल, तर्हि किमर्थमिदं सूत्रम् इति प्रष्टुः आशयः। समाधानमुक्तं ये च इग्वचनं सवर्ण अकार निवृत्त्यर्थम् इति। अत्र ये च इग्वचनम् इत्युक्ते ये च इग्घ्रस्वादेशे इति वचनं सूत्रं सवर्ण अकार निवृत्त्यर्थम्। अत्र सवर्णञ्च अकारश्च सवर्णाकारौ सवर्णाकारयोः निवृत्तिः सवर्णाकार निवृत्तिः सवर्णाकार निवृत्तिः अर्थः प्रयोजनं यस्य तत् सवर्णाकार निवृत्त्यर्थम् इत्येवं इतरेतरयोगद्वन्द्वगर्भित षष्ठी तत्पुरुष समास गर्भित बहुव्रीहि समासः अत्र अन्यपदार्थः भवति सूत्रम्। ये चैग्वचनम् इत्युक्ते ये चैग्घ्रस्वादेशे इति सूत्रं किमर्थम् इत्युक्ते सवर्ण अकार निवृत्त्यर्थम् इति। इदानीं पूर्वं द्वन्द्वः कृतः सवर्णञ्च अकारश्च सवर्णाकारौ तयोः निवृत्तिः इति। द्वन्द्वान्ते श्रूयमाणं प्रत्येकम् अभिसम्बध्यते इति न्यायेन सवर्णस्य निवृत्त्यर्थम् अकारस्य निवृत्त्यर्थञ्च इदं सूत्रम् इति प्रयोजनद्वयमत्र प्रतिपिपादयितम्। अत्र आदौ सवर्णनिवृत्त्यर्थं तावत् ये ओ ऐ औ इति चत्वारि सन्ध्यक्षराणि अर्धमात्रिकौ एकार ओकारौ प्राप्नुतः इति। कथमित्युक्ते अग्रे इदं सर्वमायाति, अथापि प्रसङ्गात् अत्रापि वक्तव्यमस्ति। सुजाते अश्वसूनृते अध्वर्यो ओद्रिभिः सुतम् इत्येवमादिषु वैदिकमन्त्रेषु ते कथम् उच्चारयन्ति इत्युक्ते सुजाते अश्वसूनृते ए इति न वदन्ति, अश्वसूनृते अध्वर्यो ओद्रिभिः सुतम् इत्येवं रीत्या अर्धमात्राकालिकः ए इति अर्धमात्राकालिकः ओ इति च अस्ति, तौ द्वौ प्राप्नुतः यत्र एकारः अस्ति एवं ओकारश्च अस्ति। अतः तन्निवृत्त्यर्थमिदं सूत्रम् इति आशयः। एवम् अकारनिवृत्त्यर्थञ्च अत्रापि पूर्वमुक्तम्। अकारस्य निवृत्तिः अकारनिवृत्तिः अकारनिवृत्तिः अर्थः प्रयोजनं यस्य तत् अकारनिवृत्त्यर्थम्। कथम् इत्युक्ते इमौ ऐचौ नाम इदानीं द्वयोः वर्णयोः ऐ औ इति द्वयोः वर्णयोः विषये उच्यते समाहारवर्णौ इति। नाम ऐ औ इति पृथग्वर्णौ न, किन्तु द्वयोः वर्णयोः समाहारः ऐ, द्वयोः वर्णयोः समाहारः औ। कथं मात्रा अवर्णस्य मात्रा इवर्ण उवर्णयोः नाम अकार इकारयोः दर्शनं वर्तते ऐकारे, अकार उकारयोः दर्शनं वर्तते औकारे इति। तयोर्द्वयोः नाम ऐकार औकारयोः ह्रस्वशासनेषु नाम ह्रस्वविधाने कदाचित् पूर्वमुक्तं किल मात्रा अवर्णस्य मात्रा इवर्णो वर्णयोः कदाचित् अवर्णः स्यात्, कदाचित् इवर्णो वर्णौ च प्राप्तौ, इवर्णो वर्णौ च इष्टौ नास्ति शङ्का, किन्तु अवर्णोऽपि प्राप्नोति। मा कदाचित् अवर्णं भूत् इत्येतदर्थमिदमुच्यते। नाम इकारः भवतु नाम इष्टमेव, उकारः भवतु नाम इष्टमेव, कदाचिदपि अकारः मास्तु इत्येतदर्थम् इदं सूत्रम् इति। अत्र प्रसङ्गात् किञ्चित् वच्मि। तयोः ह्रस्वशासनेषु कदाचित् अवर्णः इति वर्णशब्दः अकारान्तः पुंलिङ्गः प्रयुक्तः। अनन्तरं मा कदाचित् अवर्णं भूत् इत्यत्र
अयमेव वर्णशब्दः क्लीबेऽपि प्रयुक्तः। अनेन किं ज्ञायते इत्युक्ते अक्षरवाचकः वर्णशब्दः यः अस्ति अयं पुंसि क्लीबे इति लिङ्गद्वये वर्तते इति प्रसङ्गादिदमुक्तम्। एवञ्च अकारस्य निवृत्तिः इकार उकारयोरेव प्रवृत्तिश्च इष्टा, अतः एतत् प्रयोजनसिद्ध्यर्थम् एचैघ्रस्वादेशे इति सूत्रं पठितम्। तदुपरि शङ्का, भोः भवता तु अकारनिवृत्त्यर्थम् एवम् इकार उकारयोः प्रवृत्त्यर्थं च इदं सूत्रम् इति। अस्ति प्रयोजनमेतत्, नाम एवं यत् प्रयोजनमुक्तं तद् भवता तत् स्वीकर्तुं शक्यते वा इति। किं तर्हि इति, दीर्घप्रसङ्गस्तु दीर्घास्तिकः प्राप्नुवन्ति किं कारणं स्थानेन्तरतमो भवतीति। अस्य भाष्यस्य अर्थः विवरीयते। सूत्राङ्गीकारे एचां स्थाने ह्रस्वः इत्युक्ते द्विमात्राकालिकाः इकः प्राप्नुवन्ति साम्यात्। भवता किमुक्तम्, एचः ह्रस्वः एचः इक् भवति इत्युक्ते इक् नाम द्विमात्राकालिकः, नाम ईकारः ऊकारश्च प्राप्नोति। कुतः इत्युक्ते साम्यात्। कथं प्राप्नोति भोः, यतोहि भवता किमुच्यते, साम्यम् आश्रित्य उक्तं, किन्तु सवर्णत्वं भाव्यमानेन सवर्णानां ग्रहणं नास्ति इत्येकः नियमः अस्ति। अतः अत्र इकः भाव्यन्ते, नाम प्ररै इत्यत्र वा सुद्यो इत्यत्र वा अत्र सर्वत्रापि एचैघ्रस्वादिसूत्रेण अत्र इकः भाव्यन्ते, नाम विधीयन्ते इति हेतोः इकां भाव्यमानत्वेन सवर्णानां ग्रहणं नास्ति। अतः दीर्घाणाम् इकां प्राप्तिः नास्त्येव इति वक्तुं न शक्यते। कुतः इत्युक्ते भाव्यमानेन सवर्णानां ग्रहणं न इति नियमः भवद्भिः त्यक्तः। कथम् इत्युक्ते अमुना अमूभ्याम् इत्युदाहरणद्वयं स्वीकुर्मः। अत्र अदस् इति प्रातिपदिका तु पुंसि, तृतीया भक्ति एकवचने टा प्रत्ययः क्रियते। अदस् टा, अदस् आ। इदानीं सकारस्य स्थाने त्यदादीनमः इति सूत्रेण अकारादेशः भवति। अनन्तरम् अधोगणसूत्रेण उपरि कृते अद आ इति स्थिते अदसोसेर्दादुदोमः इति सूत्रेण द इत्यस्य स्थाने मकारादेशः, तदुत्तरवर्तिनः ह्रस्वस्य अकारस्य स्थाने ह्रस्वः उकारादेशश्च कृतः अमु इति जातम्। इदानीम् उदन्तशब्दः अयमस्ति इति हेतोः शेषोऽघ्यसगे इति सूत्रेण घ्यसंज्ञायाम् आङो नास्त्रियाम् इति सूत्रेण न आदेशे अमुना इति सिद्ध्यति इति किञ्चित् पार्श्वे स्थापयामः। एवम् अमूभ्याम् इत्यत्रापि एषैव प्रक्रिया। अदसुभ्यां सकारस्य स्थाने अकारादेशः त्यदादीनामः, अधोगणे पररूपम् अदभ्यां सुपजै सूत्रेण दीर्घः अकारस्य दीर्घः आकार अदाभ्याम् इति स्थिते अत्र पदसोसेर्दादुदम सूत्रानुसारेण दकारस्य स्थाने मकारादेशे, दीर्घस्य आकारस्य स्थाने दीर्घे ऊकारे च अमूभ्याम् इति सिद्ध्यति। अत्र किञ्चित् विचारयन्तु भोः। अदसोसेर्दादुदोमः इति सूत्रेण उकारः विधीयते, नाम भाव्यमानः अयम्। भाव्यमानेन सवर्णानां ग्रहणं नास्ति इति भवता उच्यते इदानीं, किन्तु अमुना इत्यत्र किं कृतं, ह्रस्वस्य अकारस्य स्थाने ह्रस्वः उकारः प्रवर्तते, एवं दीर्घस्य आकारस्य स्थाने दीर्घः उकारः प्रवर्तते इति तत्र सिद्धान्तितं। ह्रस्वस्य ह्रस्वः दीर्घस्य दीर्घ इति विवेकः इति। तर्हि यदा उकारः भाव्यमानः अस्ति तर्हि सवर्णग्रहणं कथं, ह्रस्वस्य अकारस्य ह्रस्व उकारः दीर्घस्य अकारस्य दीर्घ उकारः इति कथम्। अतः सः नियमः भवद्भिरेव त्यक्तः। यदा त्यक्तः अत्रापि एचां स्थाने इकः भवन्ति इत्युक्ते दीर्घाः इकः प्राप्नुवन्त्येव। एवञ्च प्रकृतसूत्रस्य अङ्गीकारे
దీర్ఘాణం ఇకాం నమ ఇగ్వర్ణానాం ప్రాప్తి అస్త్యేవా ఇది శంకితుః ఆశయः నంబర్ భోः సూత్రం సంపూర్ణతయా భవాన్ పశ్యతు నను చ హ్రస్వాదేశే ఇత్యుచ్యతే तेन दीर्घाः न भविष्यन्ति भवता केवलं ए च इक् तावदेव दृश्यते किन्तु सूत्रं कथं वर्तते ए च इक् ह्रस्वादेशे इति ह्रस्वादेशे इति पदम् अत्र श्रूयते ह्रस्वादेशे यदा उच्यते दीर्घाणां प्राप्तिः कथं भवति इति नाम प्रष्टुः अयमाशयः ए च इक् ह्रस्वादेशे इति सूत्रस्य अयमर्थः ह्रस्वादेशे इत्यत्र अत्रापि पूर्वं यतश्च निर्धारणमिति सूत्रेण सप्तमी ह्रस्वादेशे इति अत्रापि यथा छात्रेषु एवं गोषु इत्यत्र बहुवचनं कृतं सप्तमी बहुवचनम् अत्रापि बहुवचनान्तेन भाव्यं किन्तु सौत्रमेकवचनम् इतः पूर्वम् उक्तम् एचः इत्यत्र षष्ठी बहुवचने कर्तव्ये सति एकवचनं कथमित्युक्ते सौत्रम् एकवचनम् अत्रापि सप्तमी बहुवचने कर्तव्ये सति कथम् एकवचनम् इत्युक्ते सौत्रम् एकवचनम् इति आदिश्यमानेषु ह्रस्वेषु यः इक् सः एचः स्थाने भवति स च अर्थात् ह्रस्वः एव न दीर्घः अतः दीर्घाणां प्रसक्तिरेव अत्र नास्ति इति समाधान उच्यते भोः तस्य अन्यत् प्रयोजनमस्ति भवता किं ह्रस्वादेशे इत्युच्यते सत्यं विषयार्थमेतत् स्यात् एचः ह्रस्वप्रसङ्गे इक् भवति तत् सूत्रं नाम ह्रस्वादेशे इति पदं किं करोति एचां स्थाने ह्रस्वप्रसङ्गे इक् भवति तावदेव ईकां प्रसङ्गे ह्रस्वः भवति इति न ह्रस्वप्रसङ्गे इक् भवति नाम यत्र ह्रस्वः विधीयते तत्रैव अस्य सूत्रस्य उपस्थानं यथा स्यात् इदानीम् एवं कथनेन गुरोरनृतो अनन्त्यस्याप्येकैकस्य प्राचाम् इति सूत्रं वर्तते प्लुतविधायकं सूत्रमिति यथा देवदत्त देवदत्त इत्येवं रीत्या गुरोरनृतो अनन्त्यस्याप्येकैकस्य प्राचां देवदत्त इत्यत्र एकारः गुरुः कथं दीर्घञ्च दीर्घञ्च गुरुसंज्ञं स्यात् एतावता एकारः गुरुः भवति ऋकारः भिन्नः भवति अनन्त्यः वर्तते इति हेतोः तत्र प्लुतः क्रियते प्लुतविधौ प्लुतविधायके तु इदं सूत्रं न प्रवर्तते इत्येतदर्थम् अयं ह्रस्वः न प्रवर्ति एतदर्थं तत् ह्रस्वादेशितं चरितार्थमेव अस्मिन्श्च उपस्थिते वाक्यभेदेन एचः विधीयमानाः अन्तरतमाः दीर्घाः एव प्राप्नुवन्ति ह्रस्वस्य बाधितत्वात् दीर्घेषु कृतेषु अपवादस्य प्रवृत्त्या पुनः ह्रस्वः न स्यात् नाम भवतु भवदुक्तरीत्या दीर्घ एव भवति दीर्घानन्तरं पुनः ह्रस्वः क्रियते इत्युक्ते न ह्रस्वं बाधित्वा यदा दीर्घः प्रवृत्तः कृते दीर्घे अपवादः प्रवृत्तीति हेतोः पुनः अत्र ह्रस्वस्य सम्भवो नास्ति इति दीर्घाणाम् इकां प्राप्तिः अस्त्येव कथं वारयितुं शक्यते इति शङ्का अवशिष्टा तत्र समाधानम् उच्यते दीर्घा अप्रसङ्गस्तु निवर्तकत्वात् दीर्घाणां त्विकामप्रसङ्गः किं कारणं निवर्तकत्वात् न अनेन इको निर्वर्त्यन्ते किं तर्हि अनिको निवर्त्यन्ते सिद्धा ह्यत्र ह्रस्वा इकश्च अनिकश्च तत्र अनेन अनिको निवर्त्यन्ते एकवाक्यभावेन एचः इगेव ह्रस्वः न अन्यः इत्येवम् अनिकः व्यावर्त्यन्ते इत्यर्थः अत्र भाष्यकाराणाम् अयमाशयः दीर्घा अप्रसङ्गस्तु भवता यद्यपयमाक्षेपः कृतः दीर्घाः इकः प्राप्नुवन्ति किन्तु दीर्घाणां प्रसङ्ग एव अत्र नास्ति कुतः इत्युक्ते निवर्तकमिदं सूत्रं दीर्घाणां तु इकां न प्रसङ्गः किं कारणं निवर्तकत्वात् पश्यामः अत्र न अनेन इत्युक्ते अनेन सूत्रेण
इकः न निर्वर्त्यन्ते नाम इकां विधानार्थम् इदं सूत्रं न किं तर्हि किमर्थमिदं सूत्रम् इत्युक्ते अनिकः निवर्त्यन्ते इक् भिन्नः यः वर्तते पूर्वमुक्तम् अकारः प्राप्नोति तन्निवृत्त्यर्थम् अतः सिद्धा हि अत्र ह्रस्वाः ह्रस्वाः सिद्धाः किन्तु ते च ह्रस्वाः इकः अपि अनिकः अपि तत्र अनिकः ये वर्तन्ते तेषां निवृत्तिः अत्र क्रियते न तु इकां निर्वर्त्यर्थम् इत्युक्ते इकां विधानार्थमिदं सूत्रं नास्ति किन्तु इक् भिन्नानां निवर्तनार्थमेव इति हेतोः अत्र दीर्घाणां प्रसङ्गः नास्ति इति भाष्यकाराणाम् आशयः। एवं स्थिते एतावता अस्य सूत्रस्य प्रयोजनद्वयम् उक्तम् सवर्णनिवृत्त्यर्थम् अकारनिवृत्त्यर्थं च इदं सूत्रम् इति। इदानीं प्रयोजनद्वयमपि निराक्रियते निराकरणं चेत् सूत्रस्य प्रत्याख्यानमेव आदौ उच्यते सवर्णनिवृत्त्यर्थेन तावन्नार्थः सिद्धमेङः सस्थानत्वात् सिद्धमेतद् कथम् एङः सस्थानत्वात् इकारोकारौ भविष्यतः अर्ध एकारः अर्ध ओकारो वा न भविष्यति इति। आद्यं प्रयोजनं किं सवर्णनिवृत्त्यर्थम् इति नाम एकारः नाम अर्धमात्राकालिकः ए इति प्राप्नोति अर्धमात्राकालिकः ओ इति प्राप्नोति तन्निवृत्त्यर्थमिति न सिद्धम् एङः सस्थानत्वात् नाम समानस्थानत्वात् इति। अतः समानस्थानत्वात् तत्र एचां स्थाने इकार उकारावेव भविष्यतः अर्धमात्राकालिकः ए इति अर्धमात्राकालिक ओ इति वा न भविष्यत्येव। भाष्यकाराणाम् अयमाशयः सवर्णनिवृत्त्यर्थम् अकारनिवृत्त्यर्थं च सूत्रमिदम् इत्येवं वार्तिककृता प्रयोजनद्वयं प्रोक्तम्। आद्यस्य प्रयोजनस्य सिद्ध्यर्थं तु इदं सूत्रम् अनावश्यकम्। कुतः इत्युक्ते सिद्धमेङः सस्थानत्वात् कः आशयः इत्युक्ते तालव्यस्य एकारस्य तालव्यः इकारः इचु यशानां तालु इति वर्तते। अतः एदैतोः कण्ठतालु एतावत् किञ्चित् स्थानसाम्यम् आदाय एकारस्य तालुस्थानं भवति ऐकारस्य तालुस्थानं भवति। अनयोर्द्वयोः स्थाने ह्रस्वः इत्युक्ते समानस्थानत्वात् इचु यशानां तालु इत्युक्त इकारः एव तत्र भवति। एवम् ओष्ठ्यस्य ओकारस्य ओष्ठ्यः उकारः भविष्यति यथा उपोपध्मानीयानाम् ओष्ठौ इति उकारस्य ओष्ठौ स्थानम्। एवम् ओदौतोः कण्ठोष्ठ्यमिति ओकारस्य कण्ठोष्ठ्यं स्थानम्। अतः किञ्चित् साम्यम् आदाय ओकारस्य स्थाने नाम ओष्ठ्यस्य नाम ओष्ठस्थानिकस्य ओकारस्य स्थाने ओष्ठस्थानिकः उकार एव भविष्यति। अतः अर्धमात्रिकयोः एकार ओकारयोः अत्र प्रसङ्ग एव नास्ति इति हेतोः सवर्णनिवृत्त्यर्थम् इदं सूत्रम् अनावश्यकम् इति आशयः। तदुपरि भोः भवता उच्यते सस्थानौ इकार उकारौ इति किन्तु सस्थानतरौ अर्धमात्राकालिकौ एकारोकारौ प्रवर्तेते ननु च एङः सस्थानतरौ अर्ध एकारोकारौ एकार ओकारयोः सस्थानौ इकार उकारौ समानस्थानौ किन्तु सस्थानतरौ नाम अतिशयेन सस्थानौ समानस्थानम् इत्यर्थः। अर्धमात्रकालिकौ एकार ओकारौ भवतः इति। भोः अर्धमात्राकालिकः एकारः अर्धमात्राकालिकः ओकारः कुत्रापि नास्ति न तौ स्तः यदि हि तौ स्यात् तावेव अयम् उपदिशेत्। भोः कुत्रापि अर्धमात्राकालिकः एकारः अर्धमात्राकालिकः ओकारः नास्त्येव। यदि एतादृशौ अर्धमात्राकालिकौ एकार ओकारौ इष्टौ तर्हि भगवान् शिवः महेश्वरः माहेश्वरसूत्रेषु ऐवण् इत्यादिषु
अर्धमात्राकालिकस्य एकारस्य अर्धमात्राकालिकस्य ओकारस्य च उपदेशं कदाचित् कुर्यात् किन्तु तथा उपदेशः नास्ति। यदि हि तौ स्यातां, तौ इत्युक्ते अर्धमात्राकालिको एकार ओकारं यदि भवेतां तर्हि तावेव अयम् इत्युक्ते भगवान् परमेश्वरः तावेव इत्युक्ते तावपि इत्यर्थः। नाम अर्धमात्राकालिको एकार ओकारमपि उपदिशेत् किन्तु तथा नोपदिष्टवान् इति हेतोः अर्धमात्राकालिको एकार ओकारं न स्तः। अतः एचां स्थाने ह्रस्व इत्युक्ते ईगेव भवति इति हेतोः न पूर्वोक्तः दोषः। भोः अर्धमात्राकालिकौ एकार ओकारौ न स्तः इति भवता उच्यते किन्तु तयोर्द्वयोः प्रयोगः मया प्रदर्श्यते इति आक्षेपति। ननु च भोः छन्दोगानां सात्यमुग्रिराणायनीयाः अर्धमेकारम् अर्धमोकारञ्च अधीयते सुजाते अश्वसूनृते अध्वर्यो उद्र्भिः सुतं शुक्रन्ते एन्यत् यजतं ते एन्यत् इति। पूर्वं प्रस्तावनायाम् उपोद्घाति इदं प्रस्तुतं, सूत्रस्य लघुव्याख्यानं तत्र इदं प्रस्तुतं। यथा ते इत्युक्ते सात्यमुग्रिराणा अर्धमात्राकालिकौ एकार ओकारौ कुत्रापि न स्तः इति भवता उच्यते किन्तु मया तत्र प्रयोगः प्रदर्श्यते श्रूयताम्। कथं? ननु च भोश्छन्दोगानां सात्यमुग्रिराणायनीयाः अर्धमेकारम् अर्धमोकारञ्च अधीयते सुजाते अश्वसूनृते अध्वर्यो उद्र्भिः सुतं शुक्रन्ते एन्यत् यजतन्ते एन्यत् इति। कोऽर्थः इति चेत् अस्माभिस्तु सुजाते अश्वसूनृते अध्वर्यो अद्रिभिः सुतं शुक्रन्ते अन्यत् इत्येवं रीत्या अकारः तत्र उच्चार्यते। अद्रिभिः सुतम् अकारः उच्चार्यते, अश्वसूनृते अकारः उच्चार्यते, न तु अश्वसूनृते ओद्रिभिः सुतम् अन्यत् इत्येवं रीत्या न उच्यते। किन्तु सात्यमुग्रिराणायनीयास्तु अर्धमात्राकालिकम् ए अर्धमात्राकालिकम् ओ इति वर्णम् उच्चारयन्ति। अतः भवता किमुक्तं कुत्रापि अर्धमात्राकालिकः ए इति अर्धमात्राकालिको इति नास्ति एव इति। अत्र अस्ति, यतः अस्ति अतः एचां स्थाने अर्धमात्राकालिकः ए अर्धमात्राकालिको इति प्राप्नोत्येव इति पुनः शङ्का अवशिष्टा। तत्र समाधानमुच्यते। भोः भवदुक्तं सत्यं पार्षदकृतिरेषा तत्र भवतां नैव लोके नापि अन्यस्मिन् वेदे अर्ध एकारः अर्ध ओकारो वा अस्ति। तत्र भवताम् इत्युक्ते पूज्यानां तेषां या परिषत् सभा इत्युक्ते सात्यमुग्रिराणायनीयानां पूज्यानां या सभा तत्र भवानाम् एषा रचना तेषामेव अयं प्रयोगः। एवञ्च तदेकं विना अन्यत्र कुत्रापि अर्धमात्रकयोः प्रयोगः नास्ति। केषाञ्चिदेव तत्रापि क्वचिदेव अर्धमात्रकयोः एकारोकारयोः प्रयोगः, अन्यत्र कुत्रापि एतयोः द्वयोः वर्णयोः नाम अर्धमात्राकालिकयोः प्रयोगः नास्ति। अतः सवर्णत्वात् ह्रस्वौ इकारौ उकारावेव भवतः इति हेतोः सवर्णनिवृत्त्यर्थम् इदं सूत्रम् अनावश्यकमेव इति। इदानीम् एकं प्रयोजनम् अवशिष्टं। किं तत् प्रयोजनम्? अकारनिवृत्त्यर्थम् इति। तदर्थमपि सूत्रम् अनावश्यकं। कथम्? अकारनिवृत्त्यर्थेनापि नार्थः ऐचोश्च उत्तरभूयस्त्वात् ऐचोश्च उत्तरभूयस्त्वात् अवर्णो न भविष्यति भूयसे मात्रा इवर्णो वर्णयोः अल्पीयसी अवर्णस्य भूयस एव ग्रहणानि भविष्यन्ति तद्यथा ब्राह्मणग्रामः आनीयताम् इत्युक्ते अवर्धः पञ्चकारकी भवति इति भाष्यकाराणां पङ्क्तयः। इदानीं भाष्यकाराणाम् आशयः अत्र विवरेते। अकारनिवृत्त्यर्थमपि
ఏచైఘ్రస్వాదేశి ఇది సూత్రం అనావశ్యకం. కుతః ఐచోశ్చ ఉత్తరభూయస్త్వాత్ ఇది. ఐచోః నామ కేవలం ఐ ఔ. ఐ ఔ ఇది సంధ్యక్షరయోః అకారాంశః ఇకార ఉకారాంశౌ చ వర్తేతే. ఐకారः కంఠతాళవ్యः ఔకారः కంఠోష్ఠ్యः తాదృశः హ్రస్వः కోపి నాస్తి. అతః నామ ఐకారः ఔకారः పూర్వముక్తం, తాదృశः హ్రస్వः కోపి నాస్తి. అతః భూయసా అవయవేన వ్యపదేశः క్రియతే, తస్య నామ ఇవ సంధ్యక్షరం ఇది. అతః ఐకారే యః ఇకారः వర్తతే. జాగృత శ్రోతవ్యం, పూర్వముక్తం ఐకారः ఇత్యుక్తే అకార ఇకారయోः సమాహారः, ఔకారः ఇత్యుక్తే అకార ఉకారయోः సమాహారः. కింటు అయమత్ర విశేషः అస్తి. ఐకారే విద్యమానः అకారः ఏకమాత్రికः, తత్ర విద్యమానः ఇకారస్తు సార్ధైకమాత్రः. ఏవం ఔకారే యద్యపి అకారः వర్తతే సः ఏకమాత్రాకాలికः, ఉకారస్తు సార్ధైకమాత్రికः. అతః తత్ర అకారోచ్చారణే ఏకామాత్ర లఘీయసి. ఏవం ఇకారస్య ఉచ్చారణే ఉకారస్య చ ఉచ్చారణే సార్ధైకమాత్ర ఇది హేతోః గరీయసి. అతః పూర్వాంశः భవతి అకారः, ఉత్తరాంశः భవతి ఇకారः ఉకారశ్చ. అతః పూర్వాంశస్య అకారస్య అపేక్షయా ఉత్తరాంశే ఇకారే ఉకారే చ అర్ధమాత్ర భూయస్త్వం వర్తతే. తేన భూయస్త్వాత్ అర్థాద్ ఆధిక్యాత్ ఇకార ఉకారావేవ భవతః న కదాపి అకారः ఇది. అత్ర కశ్చన లౌకిక దృష్టాంతः ఉక్తः. నామ యత్ర ఏకస్మిన్నేవ అంశద్వయం వర్తతే, నామ అల్పీయస్త్వం ఏవం గరీయస్త్వం చ. తత్ర గరీయసాంశస్య గ్రహణం ఇత్యత్ర దృష్టాంతः అస్తి. బ్రాహ్మణగ్రామः ఆనీయతాం ఇది కేనచిత్ राज्ञा इदं वाक्यं प्रयुक्तं. नाम ब्राह्मणग्रामे यावन्तः सन्ति ते सर्वेपि आनेतव्याः इति तस्य आशयः. किन्तु ब्राह्मणग्रामः इति कश्चन ग्रामः कुत्रापि न भवति. तत्र न्यूनातिन्यूनम् अवरतः इति भाष्यकारैः प्रयोगः कृतः. अवरतः नाम न्यूनातिन्यूनम् इतरेपि पञ्च अवश्यं भवन्ति. के ते इत्युक्ते कुलालः, कर्मारः, वर्धकः, नापितः, रजकः इति. अतः न केवलं तस्मिन् ग्रामे ब्राह्मणाः एव, कुलालाश्च कर्माराश्च वर्धकाश्च नापिताश्च रजकाश्च सन्ति. किन्तु ब्राह्मणग्रामः इति कथं तत्र व्यवहारो भवति इत्युक्ते भूयस्त्वात् ब्राह्मणानां तस्मिन् ग्रामे आधिक्यं वर्तते हेतोः ब्राह्मणग्रामत्वेन यथा व्यवहारः अस्ति तद्वत् ऐकारे औकारे च इकार उकारयोरेव अर्धमात्राधिक्यात् भूयस्त्वमाश्रित्य तावेव अत्र भवतः इति हेतोः. अत्र अकार संभवो नास्ति इति हेतोः इदं सूत्रं विनापि प्रयोजनद्वयस्य सिद्धत्वात् सूत्रमिदं एचैघ्रस्वसूत्रम् अनावश्यकमेव. अनया रीत्या यत् प्रयोजनद्वयमुक्तं तदन्यतासन्धि इति हेतोः सूत्रं प्रत्याख्यातम्. एतावता अस्य पाठस्य सारः एवं भवति. प्रस्तावना, एतत् पाठसम्बद्ध उपोद्घातः, सूत्रस्य लघु व्याख्यानं, सूत्रप्रयोजनविषयिणी शङ्का तत्समाधानम्, एवं सवर्णनिवृत्त्यर्थम् अकारनिवृत्त्यर्थं च सूत्रमिदम् आवश्यकमिति प्रतिपादनं. वस्तुतः अस्य प्रयोजनद्वयस्य अन्यथा सिद्धत्वात् सूत्रम् अनावश्यकमेव इति प्रत्याख्यानम्. एवं अर्धमात्राकालिकयोः एकार ओकार कुत्रापि प्रयोगः नास्ति इति अस्मिन् सन्दर्भे प्रोक्तं. ततः प्रसङ्गवशात् ब्राह्मणग्रामः आनीयताम् इति लौकिकदृष्टान्तस्य च निरूपणम् अस्मिन् पाठे कृतम् इति एते अंशाः विस्तरेण अत्र चर्चिताः इति. एतावता अयं पाठः समाप्तः. सर्वेषां स्वस्ति.